प्रधानमंत्री नरेंद्र मोदी आभासीय माध्यमेन ब्रुनेई देशे आयोजिते षोडशे पूर्वैशिया शिखर सम्मेलने भागग्रहणं कृतवान्। प्रधानमन्त्रिणा आसियान् केन्द्रितम् एकं स्वतन्त्र मुक्त समावेशी हिन्द प्रशान्त क्षेत्रं विनिर्माणस्य प्रतिबद्धतां पुनः प्रकाशितवान्। ब्रुनेई देशस्य प्रमुखशासकस्य निमन्त्रणे प्रधानमन्त्री नरेंद्र मोदी अद्य आभासीय माध्यमेन 18 आसियान् भारत शिखर सम्मेलने भागग्रहणं करिष्यति। सम्मेलने आसियान् भारतयोः रणनीतिकसहभागितायाः समीक्षा भविष्यति। अपि च कोविड-19 स्वास्थ्य व्यापार वाणिज्य संपर्क शिक्षा संस्कृति सहितेषु प्रमुखक्षेत्रेषु प्रगतेः चर्चा भविष्यति। अधुना गृहं गृहं प्रति गत्वा सूच्यौषधाभियानं चालयिष्यते। प्रशासनं देशे यथाशीघ्रं हर घर दस्तक इति महाभियानस्य आरम्भः करिष्यति। देशे कोविड सूच्यौषधाभियानम् अग्रे नेतुं केन्द्रीय स्वास्थ्यमन्त्री मनसुख माण्डवीय राज्यानां केन्द्रशासितप्रदेशानां स्वास्थ्यमन्त्रिभिः सह उपवेशनं कृतवान्। राष्ट्रव्यापी कोविड-19 सूच्यौषधाभियानान्तर्गतम् अधुना यावत् प्रायः 4 कोट्यधिकैकार्बुदजनेभ्यः सूच्यौषधं प्रदत्तम्। सूचनानुसारं ह्यः 44 लक्षसंख्याकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तम्। नवम्बर मासान्तं यावत् सर्वेभ्यः पात्रजनेभ्यः सूच्यौषधस्य प्रथममात्रा प्रदानं देशस्य लक्ष्यम्। सूडान देशे सैन्यशासनस्य विरोधकर्तृषु लोकतन्त्रसमर्थकप्रदर्शनकारिणामुपरि गोलिकाप्रहारे 10 जनाः मृताः। राजनीतिकनेतारः सोमवासरे निगडिताः, यस्य देशव्यापी विरोधः अन्ताराष्ट्रियनिन्दा च जाता। सैन्यशासकीयसत्तायाः अनन्तरं विश्वबैङ्केन तदीया सहायता निलम्बिता। अपि च ICC T20 विश्वचषकस्पर्धायाम् अद्य ऑस्ट्रेलिया श्रीलङ्कादेशयोः द्वन्द्वः, तत्रैव अन्यस्पर्धायां वेस्ट इण्डीज़ बाङ्ग्लादेशयोः मध्ये द्वन्द्वः भविष्यति। इंग्लैण्डदेशेन बाङ्ग्लादेशम् 8 क्रीडकैः ह्यः परास्तम्। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। अथ वार्ताः। ब्रुनेई देशस्य सुल्तानस्य निमन्त्रणे प्रधानमन्त्री नरेंद्र मोदी अद्य आभासीय माध्यमेन 18 आसियान् भारत शिखर सम्मेलने भागग्रहणं करिष्यति। शिखर सम्मेलने आसियान् देशानां राष्ट्राध्यक्षाः शासनाध्यक्षाश्च भागग्रहणं करिष्यन्ति। 18 आसियान् भारत शिखर सम्मेलने आसियान् भारतयोः रणनीतिकसहभागितायाः समीक्षा करिष्यते। सममेव कोविड-19 स्वास्थ्य व्यापार वाणिज्य संपर्क शिक्षा संस्कृति सहितेषु प्रमुखक्षेत्रेषु प्रगतेः समीक्षा च करिष्यते। महामार्याः अनन्तरम् आर्थिकोन्नतिं समेत्य महत्त्वपूर्णेषु क्षेत्रीयान्तरराष्ट्रीय प्रकरणेषु चर्चा भविष्यति। आसियान् भारत शिखर सम्मेलनं प्रतिवर्षम् आयोज्यते, येन हि भारताय आसियान् देशेभ्यः सम्पृक्ततायाः अवसरः लभते। प्रधानमंत्री गतवर्षे नवंबर मासे आभासीय माध्यमेन आयोजिते 17 आसियान् भारत शिखर सम्मेलने भागं गृहीतवान् आसीत्। प्रधानमंत्री नरेंद्र मोदी आभासीय माध्यमेन ब्रुनेई देशे आयोजिते षोडशे पूर्वैशिया शिखर सम्मेलने भागग्रहणं कृतवान्। एतस्मिन् सम्मेलने आसियान् देशेषु पूर्वैशिया देशेषु च ऑस्ट्रेलिया, चीन, जापान, दक्षिण कोरिया, रूस, अमेरिका, भारत देशाः भागग्रहणं कृतवन्तः। हिंद प्रशांत क्षेत्रे प्रमुखनेतॄणां मञ्चरूपे पूर्वैशिया शिखर सम्मेलनस्य महत्तायाः पुष्टिं कुर्वता प्रधानमन्त्री नरेंद्र मोदी वदति यत् एतत् महत्त्वपूर्ण रणनीतिप्रकरणेषु चर्चायै देशान् एकत्र आनयति। शिखर सम्मेलने हिंद प्रशान्तः, दक्षिण चीन सागरः, आतंकवादः, कोरियाई प्रायद्वीपस्य म्यान्मारस्य च स्थितिः इत्येतेषु महत्त्वपूर्णक्षेत्रीयेषु अन्ताराष्ट्रियप्रकरणेषु चर्चा अभवत्। शिखर सम्मेलने प्रधानमन्त्री अन्य पूर्वैशिया देशानां नेतॄणां मध्ये विचाराणाम् आदानप्रदानम् अभवत्।
प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रधानमन्त्री आर्थिक परामर्शदातृ परिषदः पुनारचनायै अनुमतम् अस्ति। प्रसिद्धः अर्थशास्त्री डॉक्टर विवेक देवरायः 7 सदस्यात्मिकायाः एतस्याः परिषदः अध्यक्षः भविष्यति। एतस्याः संघटनं वर्षद्वयाय कृतमस्ति। एषा परिषत् प्रधानमन्त्री द्वारा समर्पितान् आर्थिकान् अन्यसम्बद्ध विषयान् विश्लेषयिष्यति, विमर्शयिष्यति च। राष्ट्रपतिः रामनाथ कोविन्दः अद्यारभ्य अक्टोबर मासस्य 30 दिनाङ्कं यावत् गुजरातस्य यात्रायां भविष्यति। श्वः भावनगरे आर्थिकरूपेण अक्षमेभ्यः आवासयोजनासम्बद्धानां परियोजनानाम् उद्घाटनं करिष्यति। राष्ट्रपतिः भावनगरजनपदस्य तलगजरदायां स्थितस्य मोरारीबापूवर्यस्य आश्रमस्य श्रीचित्रकूटधाम्नः अपि प्रवासं करिष्यति। राष्ट्रव्यापी कोविड-19 सूच्यौषधाभियानान्तर्गतम् अधुना यावत् प्रायः 4 कोट्याधिकैकार्बुदजनेभ्यः सूच्यौषधं प्रदत्तम्। एतेषु 20 लक्षाधिक 270 संख्याकेभ्यः सूच्यौषधस्य प्रथममात्रा, प्रायः 67 लक्षाधिक 31 संख्याकेभ्यः च द्वितीयमात्रा प्रदत्ता। प्राप्तायाः सूचनायाः च अनुसारं ह्यः 44 लक्षसंख्याकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तमस्ति। कोविड सूच्यौषधाभियानम् अग्रे नेतुम् आपत्कालिक कोविड सम्बद्ध सेवा, स्वास्थ्य सम्बद्ध सेवा इत्येतानि प्रकरणानि आधृत्य केन्द्रीय स्वास्थ्य मंत्री मनसुख मांडविया राज्यानां केन्द्रशासितप्रदेशानां स्वास्थ्यमन्त्रिभिः सह उपवेशनं कृतवान्। एतदतिरिक्तं प्रधानमंत्री आयुष्मान भारत स्वास्थ्य संरचनाभियानम् इति योजनायाः क्रियान्वयनम् अभिलक्ष्य चर्चा अभवत्। उपवेशने 12 राज्यानां स्वास्थ्यमन्त्रिणः, अन्यत् राज्यानां च सम्बन्धित अधिकारिणः तत्र आगताः। केन्द्रीय स्वास्थ्यमन्त्री उक्तवान् यत् यथाशीघ्रं गृहं गृहं प्रति गत्वा सूच्यौषधाभियानं प्रचालयिष्यते। हम हर घर दस्तक करके कोविड वैक्सीनेशन के लिए एक महाअभियान चालू कर रहे हैं। 1 महीने तक आज हमने निश्चय किया है कि घर घर में जाके सभी राज्य अपनी व्यवस्था करेंगे, घर घर पे जाएंगे। फर्स्ट डोज बाकी है उसको फर्स्ट डोज लगाने के लिए आग्रह करेंगे और लगाएंगे। सेकंड डोज जिन्होंने नहीं लिया है ऐसे 12 करोड़ लोगों को आइडेंटिफाई करके उसको भी वैक्सीन लगाएंगे। देश में 48 डिस्ट्रिक्ट ऐसा आइडेंटिफाई किया है जिसमें फर्स्ट डोज 50% से कम लोगों को लगाया गया है। उसको विशेष अभियान के समय में वैक्सीनेशन किया जाएगा। इस दृष्टि से कुल मिला के अगले दिनों में वैक्सीनेशन अभियान तेजी से चला के देश के नागरिकों को टीका लगे, इसलिए हमने विस्तार से चर्चा किया है। बैलिस्टिक मिसाइल इति प्रक्षेपास्त्रस्य अग्नि-5 इत्यस्य सफलतापूर्वकं प्रक्षेपणमद्य ओडिशायाः एपीजे अब्दुल कलाम द्वीपतः जातम्। अग्नि-5 इत्यस्य लक्ष्यम् अत्यन्तं केन्द्रितमस्ति। 5,000 किलोमीटर लक्ष्यभेदने च सामर्थ्यवदस्ति। सफलप्रक्षेपणं भारतस्य विश्वसनीय न्यूनतमप्रतिरोधकक्षमतायाः नीतेः अनुरूपमस्ति, यत् पूर्वोपयोगनिषेधस्य प्रतिबद्धतां रेखाङ्कितां करोति। भारतं सूडान दक्षिण सूडानयोः शान्ति विकासयात्रायां तदीयसमर्थने स्थास्यति। संयुक्तराष्ट्रे भारतस्य स्थायी अभियाने परामर्शदात्रा ए अमरनाथेन उक्तं यत् भारतं दीर्घकालं यावत् सहयोगिरूपेण शान्ति विकासदिशि सूडान दक्षिण सूडानयोः यात्रायां सहयोगी भविष्यति। सः संयुक्तराष्ट्रसुरक्षापरिषदि एतदुक्तवान्। अथ च उभयोः देशयोः विकासे भारतस्य योगदानमपि संसूचितम्। तेन एतदपि उक्तं यत् उभाभ्यां देशाभ्यां सह दीर्घकालतः एव भारतस्य लाभप्रदाः मैत्रीपूर्णाः सम्बन्धाः सन्ति। अमरनाथः अबे क्षेत्रे मानवीयस्थितिविषये अपि उल्लेखं कृतवान्। तेन उक्तम् एतस्मिन् क्षेत्रे मानवीयस्थितिः विशेषरूपेण कोविड महामार्याः सन्दर्भे समाह्वानपूर्णा अस्ति।
सूडानदेशे सैन्यशासनस्य विरोधकर्तृषु लोकतन्त्रसमर्थकप्रदर्शनकारिणामुपरि गोलिकाप्रहारे 10 जनाः मृताः। राजनीतिकनेतारः सोमवासरे निगडिताः आसन्, यस्य देशव्यापी विरोधः अन्ताराष्ट्रियनिन्दा च जाता। सैन्यशासकीयसत्तायाः अनन्तरं विश्वबैङ्केन तदीया सहायता निलम्बिता। सूडाने सैन्यशासकीयसत्तायाः अनन्तरं विश्वबैङ्केन तदीया सहायता अपि निलम्बिता। प्रधानमन्त्रिणा सह तत्रत्याः राजनीतिकनेतारः सोमवासरे निगडिताः। उच्चतमन्यायालयेन पेगासस् गुप्तचर्या प्रकरणे त्रिसदस्यात्मिकया विशेषज्ञसमित्या परिशीलनाय आदेशः कृतः। समितेः अध्यक्षताम् उच्चतमन्यायालयात् प्राप्तावकाशः न्यायाधीशः न्यायमूर्तिः आर्वी रवीन्द्रनः करिष्यति। एतेन सह एव समित्याम् आलोकजोशी सन्दीप ओबेरायः च स्तः। उच्चतमन्यायालयेन स्वीये आदेशे उक्तं यत् नागरिकाणां निजतायाः अधिकारः अतीव महत्त्वभूतः अस्ति। एतत् सम्बद्धाः सर्वप्रकारकाः सन्देहाः अवश्यं दूरीकरणीयाः। प्रधानन्यायाधीशः NV रमन्नाः, न्यायमूर्तिः सूर्यकान्तः, न्यायमूर्तिः हिमा कोलः इत्येतेषां खण्डपीठेन उक्तं विशेषज्ञसमित्याः परिशीलनानन्तरं सर्वं स्पष्टं भवेदिति। ध्यातव्यमस्ति यत् उच्चतमन्यायालयस्य निरीक्षणे एषा समितिः कार्यं करिष्यति। 8 सप्ताहानन्तरं पुनः एतस्मिन् प्रकरणे वादश्रवणं भविष्यति। ICC T20 विश्वचषकस्पर्धायाम् अद्य ऑस्ट्रेलिया-श्रीलङ्का देशयोः द्वन्द्वः भविष्यति। तत्रैव अन्यस्पर्धायां वेस्ट इण्डीज़ बाङ्ग्लादेशयोः मध्ये द्वन्द्वः भविष्यति। इंग्लैंड देशेन बाङ्ग्लादेशं 8 क्रीडकैः ह्यः परास्तम्। भारतस्य PV सिन्धुः फ्रेंच ओपन बैडमिण्टन स्पर्धासु महिला एकलवर्गस्य द्वितीयचरणं सम्प्राप्ता। द्विवारं ओलम्पिक पदकविजेत्री वर्तमाने विश्वप्रसिद्धा क्रीडिका सिन्धुः डेन्मार्कस्य जूली जैक बसन इत्येतां 35 मिनिटावधौ 21-15, 21-18 इत्येतैः अङ्कैः पराजितवती। क्रीडायाः द्वितीयचरणे एषा डेन्मार्कस्य लिन् क्रिस्टोफर्सन् इत्येनां सम्मुखीकरिष्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।